इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द शर्मा। आदौ मुख्य वार्ताः। गुजराते विधानसभा निर्वाचन क्रमे राजनीतिक वातावरणं उष्णत्वं भजते। प्रधानमंत्री नरेन्द्र मोदी अद्य गुजराते चतस्रः जनसभाः सम्बोधयिष्यति। केन्द्रीयः गृहमंत्री अमित शाहः अद्य नवदेहल्यां सुप्रसिद्धस्य अहोम जनरल लचित बरफुकन वर्यस्य चतुःशततमे जयन्ती समारोहे भागं ग्रहीष्यति। केन्द्रीयः सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः प्रोक्तवान् यत् केन्द्रशासनेन शीघ्रमेव डिजिटल मीडिया इति आंकिकी अन्तर्जालीय वार्ताहर प्रभागस्य नियमनाय विधिपत्रम् आनयिष्यते। अपि च क्रीडावार्तासु फीफा विश्वचषक प्रतिस्पर्धायां बेल्जियम देशेन गतरात्रौ कतरदेशस्य अहमद बिन अली क्रीडांगणे स्वीयोद्घाटन समूहे एफ इत्यन्तर्गतं कनाडादेशः 1-0 इत्यन्तरालेन पराजितः। अथ वार्ताः विस्तारेण। गुजराते विधानसभा निर्वाचन क्रमे राजनीतिक वातावरणं उष्णत्वं भजते। प्रधानमंत्री नरेन्द्र मोदी अद्य गुजराते चतस्रः जनसभाः सम्बोधयिष्यति। गुजराते सर्वाणि राजनीतिक दलानि पूर्णक्षमतया राज्ये प्रचाराभियाने संलग्नानि सन्ति। दलानां शीर्षस्थाः नेतारः जनसभा माध्यमेन प्रचार संलग्नाः दरीदृश्यन्ते। भारतीय जनता पार्टी दलस्य वरिष्ठो नेता प्रधानमंत्री नरेन्द्र मोदी अद्य अनवरतं द्वितीय दिने चतस्रः जनसभाः सम्बोधयिष्यति। प्रधानमंत्री श्रीमोदी मोडासा, पालनपुर, दहेगाम, बावला क्षेत्रेषु नैर्वाचिक जनसभासु भागं ग्रहीष्यति। भाजपा दलस्य राष्ट्रियाध्यक्षं जेपी नड्डा इत्यमुं समेत्य नैकेषां केन्द्रीय मन्त्रिणामपि जनसभा सम्बोधनस्य कार्यक्रमः अद्य सुनिश्चितः। तत्रैव कांग्रेस दलस्य नेता मोहन प्रकाशः कच्छ क्षेत्रे, तारिक अनवरश्च भुज क्षेत्रे प्रचारं करिष्यति। आम आदमी पार्टी दलस्य नैके नेतारः अपि अद्य जनसभाः सम्बोधयिष्यन्ति। केन्द्रीयः गृहमंत्री अमित शाहः अद्य नवदेहल्यां सुप्रसिद्धस्य अहोम जनरल लचित बरफुकन वर्यस्य चतुःशततमे जयन्ती समारोहे भागं ग्रहीष्यति। असम शासनेन समायोज्यमानः त्रिदिवसीयः कार्यक्रमः एषः गतदिने राष्ट्रिय राजधान्यां समारब्धमासीत्। कार्यक्रमस्य प्रथमे दिने केन्द्रीयः वित्तमन्त्री निर्मला सीतारमणः समारोहे समायोज्यमानायाः प्रदर्शन्याः उद्घाटनं कृतवती। कार्यक्रमस्य एतस्य माध्यमेन राज्य शासनस्य उद्देश्यमस्ति यत् अहोम शूरवीरस्य वीरता विषये राष्ट्रिय अन्ताराष्ट्रिय स्तरे जागरूकतोत्पादनं भवेत्, येन सरायाघाट नाम्नः प्रसिद्धे युद्धे मुगलसैन्यं पराजितमासीत्। लचित बरफुकनस्य चतुःशततमी जन्मजयन्तीमाधृत्य सम्पूर्णे असमप्रदेशे नैके कार्यक्रमाः समायोज्यन्ते। केन्द्रीयः सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः प्रोक्तवान् यत् केन्द्रशासनेन शीघ्रमेव डिजिटल मीडिया इति आंकिकीय अन्तर्जालीय वार्ताहर प्रभागस्य नियमनाय विधिपत्रम् आनयिष्यते। गतदिने जयपुरनगरे समाचारपत्रस्य रजत जयन्ती समारोहं सम्बोधयन् श्री ठाकुरः प्रोक्तवान् यत् सम्प्रति डिजिटल मीडिया इति आंकिकीय अन्तर्जाल सम्बद्धेभ्यः पत्रकारेभ्यः अपि अनुमतिः प्रदास्यते। श्री ठाकुरः प्रोक्तवान् यत् एतत् पूर्वं वार्ताप्रभागस्य एकीकृतः एव सञ्चारः आसीत्, परं सम्प्रति विकासेन सह सञ्चारः अपि बहुपदत्वयुतः जातः। सूचना प्रसारण मन्त्रिणा अनुराग सिंह ठाकुरेण वार्ता जगत सम्बद्धाः जनाः भयभ्रमरहित सूचना प्रसारणाय समाहूताः। अन्ते च क्रीडावार्तासु फीफा विश्वचषक प्रतिस्पर्धायां बेल्जियम देशेन गतरात्रौ कतरदेशस्य अहमद बिन अली क्रीडांगणे स्वीयोद्घाटन समूहे एफ इत्यन्तर्गतं कनाडादेशः 1-0 इत्यन्तरालेन पराजितः। स्पर्धायां प्रथमे मिची बशुआई इत्यनेन स्पर्धायां एकमात्रेण गोलांकेन बेल्जियम देशस्य विजययात्रा समारब्धा। इति वार्ताः।